నారాయణీయం 89వ దశకం మృగాసురవధం విష్ణుపరత్వం. रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्य तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीयेच्युतिकथा सद्य प्रसाद ऋषितान् विधिशङ्करादीन् केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं मृगासुर उदाहरणं किलास्मिन् सकुनिज सतु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेशगिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु तपस्तद्वाघोरं सकलु कुपितः सप्तमदिने शिरश्चित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नादात् वौव्रे भवति विमुखानां क्व शुभदीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत् सोतरुद्रं दैत्याद्भीत्या मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्त मुद्वीक्ष्य सर्वं दूरादेवाग्रदस्वं पटुवटुवपुषा तस्तिषे दानवाय भद्रं ते साकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपतश्चिन्नपातं भ्रंसो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समाधिसन्नधिकसत्त्वतां वेदितुम् अयं पुनरनादरादुदितरुद्धरोषे विधौ हरेऽपि च दिहिं शिशौ गिरिजयाधृते त्वामगात् सुप्तं रमाङ्कभुवि पङ्कजलोचनं त्वां विप्रे विनिनतिपदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा ददिरे विमोक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोच्चैकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।